वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पुत्रस्य नामधेयस्य पत्नी समेतस्य पुत्रस्य सपुत्रकस्य सबान्धकस्य क्षेम स्थैर्य धैर्य वीर्य विजय हभय आयुः आरोग्य ऐश्वर्य अभिवर्धड्डं सकलकार्य अनुकूल सिद्धड्डं पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्यमुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद।
यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतु गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्गुस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञियेमा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ध्रुवयो ध्रुवासे ध्रुवयो निमासे दशाधुया ओघ्यास्य केतुं प्रथमञ्जोषाणाश्विना ध्वर्यो सादयदामिह त्वाः कुलायिने घृतवते पुरं देस्यो नेसे दशदन पृथिव्याः अभित्वाः रुद्रावसवो गृह्णन्ति मा ब्रह्मा पेपेः सौभागायाश्विना ध्वर्यो सादयतामिह त्वा स्वैर्दक्षैर्दक्षापितेखसे ददेवानाग् सुम्ने बृहते ऋणाय
पितेवेधि सोनवासुषेवाश्वावेशा अन्वासं वेशस्वाश्विना ध्वर्यो सादयतामिह त्वा पृथिव्या पुरेशमस्यप्सो नामतां त्वा विश्वे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवादेहसेद प्रजावादस्मै द्रविणायजस्वाश्विना ध्वर्यो सादयतामिह त्वा आदित्यास्त्वा पृष्ठे सादयाम्यन्तरिक्षस्य धर्त्रे विष्टम्भनें दिशामधिपत्नीं भुवनानाम् ऊर्म्यद्रप्सो अपामासे विश्वकर्मातर्षे रश्विना ध्वर्यो सादयतामिह त्वा शुक्रश्च शुचश्चग्रेष्मा ऋतो अग्नेरन्धश्लेषसे कल्पे तान् यावाः पृथिवे कल्पदामाप ओषधयः कल्पं दामग्नयः प्रथमम ज्येष्ठ्याय सव्रतः ये अग्नयः समानसों धरां द्यावाः पृथिवे इमे ग्रेष्माः ऋतो अभिकल्पमाना इन्द्रमिव देव अभिसंवेशन्ततया देवतयाङ्गिरस्व ध्रुवे सेदतम् सजोर्ऋतुभ्यः सजोर्वेदाभ्यः सजोर्देवैः सजोर्देवैर्वायो नाधैः अग्नये त्वा श्वानराय सजोर्ऋतुभ्यः सजोर्वेदाभ्यः सजो वसोभ्यः सजोर्देवैर्वायो नाधैः अग्नये त्वा वैश्वानरायाश्विना ध्वर्यो सादयतामिह त्वा सजोर्ऋतुभ्यः सजोर्वेदाभ्यः सजो रुद्रे सजोर्देवैर्वायो नादैः अग्नये त्वा वैश्वानरायाश्विना ध्वर्यो सादयतामिह त्वा सजोर्ऋतुभ्यः सजोर्वेदाभ्यः सजोरादित्ये सजोर्देवे सजोर्देवैर्वायो नादैः अग्नये त्वा वैश्वानरायाश्विना ध्वर्यो सादयतामिह त्वा सजोर्ऋतुभ्यः सजोर्विधाभ्यः सजोर्विश्वेर्देवे सजोर्देवैर्वायो नाधैः अग्नये त्वा वैश्वानरायाश्विना ध्वर्यो सादयतामिह त्वा प्राणं मे बाह्यपानं मे बाह्यव्यानं मे बाहे चक्षुर्म उर्व्याविभाहे श्रोत्रं मे श्लोकया अपः पिण्डौषधेर्जन्वद्विपादवचतुष्पात् पाहि दिवो वृष्टिमेरया मूर्धावयः प्रजापतिश्छन्दक्षत्रं वयो मयं दन्छन्दाः विष्टम्भो वयोधिपतिश्छन्दो विश्वगाः मावयः परमेष्ठे छन्दाः
वस्तो वयो विबलं छन्दो वृष्टिर्वयो विशालं छन्दः पुरुषो वयस्तन्द्रं छन्दो व्याघ्रो वयो न दृष्टं छन्दः सिंहो वयश्चतुच्छन्दः पष्ठवाट् वयो बृहते छन्दः उक्षावयः ककुच्छन्दः ऋषभो वयस्ततो बृहते छन्दः अनड्वान्वयः पङ्क्तिच्छन्दो धनुर्वयो जगते छन्दः त्रयर्वयस्त्रिष्टच्छन्दो आदित्यवाट्वयो विराट् छन्दः पञ्चाविर्वयो गायत्रे छन्दः त्रिवत्सो वय उष्णच्छन्दः तुर्यवाट्वयो अनुष्टुप्छन्दो लोकं प्रणता अस्येन्द्रं विश्वाः इन्द्राग्ने अव्यधमानामिष्टागान्द्रग्हतं युवम् पृष्ठे नद्या वा पृथिवी अन्तरिक्षं च विबाधसे विश्वकर्मा त्वा साधयत्वन्तरिक्षस्य पृष्ठे व्यचस्वतीं प्रथस्वतीम् अन्तरिक्षं यच्छान्तरिक्षं दृग्हान्तरिक्षं माहिज्ञसेः विश्वस्मै प्राणाय पानाय ज्ञानाय दानाय प्रतिष्ठायै चरित्राय वायुष्वाभिपातो मह्या स्वस्त्याच्छर्देशा सन्तामेनतया देवतयांगिरस्व ध्रुवासे दा नभश्च नभस्यश्च वार्षिका ऋतो अग्निरन्तश्लेषसे कल्पेतां यावा पृथिवे कल्पं दामापवोषाधयः कल्पं मग्नयः प्रथमम ज्येष्ठ्याय सौरदाः ये अग्नयः समानसान्दराद्या वा पृथिवे इमे वार्षिकारतो अभिकल्पमानो इन्द्रामिव देवा अभिसंवेशन्तु तया देवतयांगिरस्वध्रुवे दतम् ईशश्चोर्जश्च शारदारतो अग्निरन्तश्लेषसे कल्पेतान्या वा पृथिवे कल्पं दामापवोषाधय कल्पं दामग्नयः प्रथमम ज्येष्ठ्याय सौरदाः ये अग्नयः समानसान्दराद्या वा पृथिवे इमे शारदारतो अभिकल्पमानो इन्द्रामिव देवा अभिसंवेशन्तु तया देवतयांगिरस्वध्रुवे दताम् आयुर्मे पाहि प्राणं मे बाह्यपानं मे पाहि यानं मे पाहि चक्षुर्मे पाहि श्रोत्रं मे पाहि वाचं मे पिन्व मनो मे जन्मात्मानं मे पाहि ज्योतिर्मे यच्छ माच्छन्द प्रमाच्छन्द प्रतिमाच्छन्दो
अस्त्रे वयच्छन्दाः पङ्क्तिच्छन्दा उष्णच्छन्दाः बृहते छन्दो अनुष्टुप्छन्दो विराट् छन्दो गायत्रे छन्दाः त्रिष्टुप्छन्दो जगते छन्दाः पृथिवे छन्दोऽन्तरिक्षं छन्दोऽद्योश्छन्द समाश्छन्दाः नक्षत्राणिश्छन्दो वाक्छन्दाः मनश्छन्दः कृषिच्छन्दो हिरण्यञ्छन्दो गौश्छन्दाः अजाश्छन्दो श्वच्छन्दाः अग्निर्देवता वादो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवता इंद्रो देवता वरुणो देवता ध्रुवासे धरुणा धत्रियासे आयुषे त्वा वर्चसे त्वा कृष्ये त्वा क्षेमाय त्वा यन्त्रेराट् यन्त्रियासि यमाने ध्रुवासे धरित्रे ऋषेत्वार्ये त्वा रय्ये त्वा पोषाय त्वा आशस्त्रवृद्धान्तः पञ्चदशो व्योमा सप्तदशो धरुणाय कविघ्नशप्रथोऽर्तिरष्टादशः तपो नवदशो भेवर्तः विघ्नसो वर्चो अत्वा विघ्नस सम्भरणस्त्रयो विघ्नसो योनिश्चतुर्विघ्नसः गर्भा पञ्च विघ्नस ओजस्त्रनवक्रतो रेकतृघ्नश प्रतिष्ठा त्रयस्त्रिघ्नश भद्रस्य विष्टपञ्चतुस्त्रिघ्नशः नाकषत्रिघ्नश विवर्तो अष्टाचत्वारिघ्नश भर्त्रं चतुष्टोमः अग्निर्भागस्य दीक्षाया अधिपत्यं ब्रह्मस्पृत त्रिवृस्तोमः इन्द्रस्य भागस्य विष्णोराधिपत्यं क्षत्रज्ञ स्मृतं पञ्चदशस्तोमः नृचक्षसां भागस्य धातुराधिपत्य जनित्रज्ञ स्मृतज्ञ सप्तदशस्तोमः मित्रस्य भागस्य वरुणस्याधिपत्यं दिवो वृष्टिर्वातस्पृत एकविघ्नसस्तोमः रसोणां भागस्य रुद्राणामाधिपत्यं चतुष्पात् स्मृतं चतुर्विघ्नसस्तोमः आदित्यानां भागस्य मरुतामाधिपत्यं गर्भस्पृत पञ्चविघ्नसस्तोमः अदितेर्भागस्य पोष्ण आधिपत्यमोजस्पृत त्रिनवस्तोमः देवस्य सदतर्भागस्य बृहस्पतेराधिपत्यज्ञ समेचेर्दशस्पृताश्चातुष्टोमस्तोमः यवानां भागस्य यवानामाधिपत्यं प्रजास्पृताश्चातुश्चत्वारिज्ञ सस्तोमः
ऋभूणां भागोऽस्य विश्वेषा देवानामाधिपत्यं भूतग्रस्पृतन्त्रायस्तृग सस्तोमः सहश्च सहस्यश्च हैमन्तिका ऋतो अग्नेरन्धश्लेषोऽसि कल्पेतां यवा पृथिवे कल्पं दामाप ओषधयः कल्पं दामग्नय प्रथममज्जेष्ठ्याय सौरादोः ये अग्नयः समानसोऽन्तराद्या वा पृथिवी इमे हैमन्दिकारतो अभिकल्पमाना इन्द्रमिव देवा अभिसंवेशन्तो तयो देवतायाङ्गिरस्वध्रुवे सेदतम् एकयास्तुवद प्रजा अधीयन्त प्रजापतिरधिपतिरासे तिस्रभिरस्तुवद ब्रह्मा सृज्यत ब्रह्माणस्पति रधिपतिरासीत् पञ्चभिरस्तुवद भूतान्यसृज्यन्त भूतानां पतिरधिपतिरासीत् सप्तभिरस्तुवत सप्तर्षयो सृज्यन्त धाताधिपतिरासीत् नवभिरस्तुवत पितरो सृज्यन्ताधिति तथे पत्न्यासेदेकादशभिरस्तुवत ऋतवो सृज्यन्तार्तवा अधिपतय आसन् त्रयोदशभिरस्तुवत मासा असृज्यन्त संवत्सरो धिपतिरासीत् पञ्चदशभिरस्तुवत क्षत्रमासृज्यतेन्द्रोऽधिपतिरासीत् सप्तदशभिरस्तुवत ग्राम्या पशवो सृज्यन्त बृहस्पतिरधिपतिरासीन्नवदशभिरस्तुवत शूद्रार्या आसृज्येतामहोरात्र अधिपत्नी आस्ताम् एकविज्ञसत्यास्तुवतैकाशफा पशवो सृज्यन्त वरुणाधिपतिरासे त्रयो विज्ञसत्यास्तुवत क्षुद्रा पशवो सृज्यन्त पूषाधिपतिरासीत्
प्राची दिशां वसन्तः ऋतूनाम् अग्निः देवता ब्रह्मा द्रविणम् विवृतित्रे वृते स्तोमः सः पञ्चदश वर्तनिरिति पञ्चदश वर्तनिः त्र्यविरितित्रि अविः वयः कृतम् अयानाम् पुरो वात इति पुरः वातः वातः सानगः ऋषिः दक्षिणा दिशाम् ग्रीष्मः ऋतूनाम् इन्द्रः देवता क्षत्रम् द्रविणम् पञ्चदश इति पञ्चदशः स्तोमः सः सप्तदश वर्तनिरिति सप्तदश वर्तनिः दित्यवाडिति दित्यवाट् वयः त्रेता अयानाम् दक्षिणात् वात इति दक्षिणात् वातः वातः सनातन इति सनातनः ऋषिः प्रतीची दिशाम् वर्षाः ऋतूनाम् विश्वे देवाः देवता विट् द्रविणम् सप्तदश इति सप्तदशः स्तोमः सः एकविगुंश वर्तनिरित्येकविगुंश वर्तनिः त्रिवत्स इति त्रिवत्सः वयः द्वापरः अयानाम् पश्चाद्वात इति पश्चात् वातः वातः अहभूनः ऋषिः उदीची दिशाम् शरत् ऋतूनाम् मित्रावरुणाविति मित्रावरुणौ देवता पुष्टम् द्रविणम् एकविगुंश इत्येकविगुंशः स्तोमः सः त्रिनववर्तनिरिति त्रिनववर्तनिः तुर्यवाडिति तुर्यावाट् वयः आस्कन्द इत्यास्कन्दः अयानाम् विश्वग्वात इति विश्वक् वातः वातः सुपर्ण इति सुपर्णः ऋषिः पितरः पितामहाः परे अवरे ते नः पान्तु ते नः अवन्तु अस्मिन् ब्रह्मन् अस्मिन् क्षत्रे अस्याम् आशिषीत्या आशिषि अस्याम् पुरोधायामिति पुरः धायाम् अस्मिन् कर्मन् अस्याम् देवहूत्यामिति देवहूत्या तुर्यवाडिति तुर्यावाट् वयः आस्कन्द इत्या आस्कन्दः अयानाम् उत्तराद्वात इत्युत्तरात् वातः वातः प्रत्नः ऋषिः ऊर्ध्वा दिशाम् हेमन्त शिशिराविति हेमन्त शिशिरौ ऋतूनाम् बृहस्पतिः देवता वर्चः द्रविणम् त्रिनव इति त्रिनवः स्तोमः सः त्रयस्त्रिगुंश वर्तनिरिति त्रयस्त्रिगुंश वर्तनिः पष्ठवादिति पष्ठवात् वयः अभिभूरित्यभिभूः अयानाम् विश्वग्वात इति विश्वक् वातः वातः सुपर्ण इति सुपर्णः ऋषिः पितरः पितामहाः परे अवरे एते नः परे अवरे ते नः पान्तु ते नः अवन्तु अस्मिन् ब्रह्मन् अस्मिन् क्षत्रे अस्याम् आशिषीत्या आशिषि अस्याम् पुरोधायामिति पुरः धायाम् अस्मिन् कर्मन् अस्याम् देवहूत्यामिति देवहूत्याम् ध्रुवक्षितिरिति ध्रुवाक्षितिः ध्रुवयोनिरिति ध्रुवयोनिः ध्रुवा असि ध्रुवाम् योनिम् एति सीदा साध्या उख्यस्या केतुम् प्रथमम् पुरस्तात् अश्विना अध्वर्यो इति साधयताम् इह त्वा स्वे दक्षपितेति दक्षपिता इह सीदा देवत्रेति देवात्रा पृथिवी बृहती रराणा स्वासस्थेति सु आसस्था तनुवा आसमिति विशस्व पिता इव एधि सूनवे एति सुषेवेति सुषेवा अश्विना अध्वर्यो इति साधयताम् इह त्वा कुलायिनी वसुमतीति वसुमती वयोधा इति वयः धाः रयिम् नः वर्धा बहुलम् सुवीरमिति सुवीरम् अपेति अमतिम् दुर्मतिमिति दुःमतिम् बाधमाना राजः पोषे यज्ञपतिमिति यज्ञपतिम् आभजन्तीत्या आभजन्ति सुवः देहि यजमानाय पोषम् अश्विना अध्वर्यो इति साधयताम् इह त्वा अग्नेः पुरीशम्
असि देवयानीति देवयानी तां त्वा विश्वे अभीति गृह्णन्तु देवाः स्तोम पृष्ठेति स्तोम पृष्ठा घृतवतीति घृतवती इह सीदा प्रजावदिति प्रजावत् अस्मै इति द्रविणा एति यजस्व अश्विना अध्वर्यो इति साधयता इह त्वा दिवः मूर्धा असि पृथिव्याः नाभिः विष्टम्भनीति विस्तम्भनी दिशाम् अधिपत्नीत्यधिपत्नी भुवनानाम् ऊर्मिः द्रप्सः अपाम् असि विश्वकर्मेति विश्वकर्मा आते ऋषिः अश्विना अध्वर्यो इति साधयता इह त्वा सजोरिति साजोः ऋतुभिरित्युर्तुभिः सजोरिति साजोः विधाभिरिति विधाभिः सजोरिति साजोः वसुभिरिति वसुभिः सजोरिति साजोः रुद्रैः सजोरिति साजोः आदित्यैः सजोरिति साजोः विश्वैः देवैः सजोरिति साजोः देवैः सजोरिति साजोः देवैः वयोनाथैरिति वयः नाथैः अग्नये त्वा वैश्वानराय अश्विना अध्वर्यो इति साधयता इह त्वा प्राणमिति प्राणं मे पाहि अपानमित्यपानं मे पाहि व्यानमिति विअनं मे पाहि चक्षुः मे उर्व्या वीति भाहि श्रोत्रं मे श्लोकया अपः पिन्वा ओषधीः जिन्वा द्विपादिति द्विपात् पाहि चतुष्पादिति चतुः पात् अवात् दिवः वृष्टिम् उदिति ईरया त्र्यविरिति त्रि अविः वयः त्रिष्टुप् छन्दः दित्यवाडिति दित्यावाट् वयः विराडिति विराट् छन्दः पञ्चाविरिति पञ्चा अविः वयः गायत्री छन्दः त्रिवत्स इति त्रिवत्सः वयः उष्णिः छन्दः तुर्यवाडिति तुर्यवाट् वयः अनुष्टुबित्यनुस्तुप् छन्दः पष्ठवादिति पष्ठवात् वयः बृहती छन्दः उक्षा वयः सतो बृहतीति सतः बृहती छन्दः ऋषभः वयः ककुत् छन्दः धेनुः वयः जगती छन्दः अनड्वान् वयः पंक्तिः छन्दः बस्तः वयः विबलमिति विबलं छन्दः वृष्णिः वयः विशालमिति विशालं छन्दः पुरुषः वयः तन्द्रं छन्दः व्याघ्रः वयः अनाधृष्टमित्यनाधृष्टं छन्दः सिगंहः वयः छदिः छन्दः विष्टम्भ इति विस्तम्भः वयः अधिपतिरित्यधिपतिः छन्दः क्षत्रं वयः मयन्दं छन्दः विश्वकर्मेति विश्वकर्मा वयः परमेष्ठी छन्दः मूर्धा वयः प्रजापतिरिति प्रजापतिः छन्दः इन्द्र अग्नि इति इन्द्र अग्नि अव्यथमानाम् इष्टकाम् दृगम्हतम् युवम् पृष्ठेन द्यावा पृथिवी इति द्यावा पृथिवी अन्तरिक्षं च वीति बाधता विश्वकर्मेति विश्वकर्मा त्वा आसादयतो अन्तरिक्षस्य पृष्ठे यतस्वतीं प्रथस्वतीं भास्वतीं सूरिमतीमिति सूरिमतीम् एति या द्यां भासि एति पृथिवीम् एति उरु अन्तरिक्षम् अन्तरिक्षं यच्छ अन्तरिक्षं दृगंह अन्तरिक्षं मा हिगंसीः विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय व्यानायेति विअनाय उदानायेत्युत अनाय प्रतिष्ठाय इति प्रतिष्ठायै चरित्राय वायुः त्वा अभीति पातु मह्यात् स्वस्त्या छर्दिशा शन्तमेनेति शन्तमेनातया देवतया अंगिरस्वत् ध्रुवा सीता राज्ञी असि प्राची दिक् विराडिति विराट् असि दक्षिणा दिक्
सम्राडिति सम्राट् असि प्रतीचि दिक् स्वराडिति स्वराट् असि उदीचि दिक् अधिपत्नीत्यधिपत्नी असि बृहति दिक् आयुः मे पाहि प्राणमिति प्राणम् मे पाहि अपानमित्यपानम् मे पाहि व्यानमिति विअनम् मे पाहि चक्षुः मे पाहि श्रोत्रम् मे पाहि मनः मे जिह्वा वाचम् मे पिन्वा आत्मानम् मे पाहि ज्योतिः मे यच्छ मा छन्दः प्रमेति प्रमा छन्दः प्रतिमेति प्रतिमा छन्दः अश्रीभिः छन्दः पंक्तिः छन्दः उष्णिः छन्दः बृहति छन्दः अनुष्टुभित्यनुष्टुप् छन्दः विराडिति विराट् छन्दः गायत्री छन्दः त्रिष्टुप् छन्दः जगति छन्दः पृथिवी छन्दः अन्तरिक्षं छन्दः द्यौः छन्दः समाः छन्दः नक्षत्राणि छन्दः मनः छन्दः वाक् छन्दः कृषिः छन्दः हिरण्यं छन्दः गौः छन्दः अजा छन्दः अश्वः छन्दः अग्निः देवता वातः देवता सूर्यः देवता चन्द्रमाः देवता वसवः देवता रुद्राः देवता आदित्याः देवता विश्वे देवाः देवता मरुतः देवता बृहस्पतिः देवता इन्द्रः देवता वरुणः देवता मूर्धा असि राट् ध्रुवा असि धरुणा यन्त्री असि यमित्री इषे त्वा ऊर्जे त्वा कृष्यै त्वा क्षेमाय त्वा यन्त्री राट् ध्रुवा असि धरणी धर्त्री असि धरित्री आयुषे त्वा वर्चसे त्वा ओजसे त्वा बलाय त्वा आशुः त्रिवृदिति त्रिवृत् भान्तः पञ्चदश इति पञ्चादशः व्योमेति ओमात् सप्तदश इति सप्तादशः प्रतूर्तिरिति प्रातूर्तिः अष्टादश इत्यष्टादशः तपः नवदश इति नवादशः अभिवर्त इत्यभिवर्तः सविगंश इति सविगंशः धरुणः एकविगंश इत्येकविगंशः वर्चः द्वाविगंशः संभरण इति संभरणः त्रयोविगंश इति त्रयः विगंशः योनिः चतुर्विगंश इति चतुर्विगंशः गर्भाः पञ्चविगंश इति पञ्चविगंशः ओजः त्रिनव इति त्रिनवः कर्तुः एकत्रिगंश इत्येकत्रिगंशः प्रतिष्ठेति प्रतिष्ठा त्रयस्त्रिगंश इति त्रयः त्रिगंशः वृद्धस्याविष्टपं चतुस्त्रिगंश इति चतुः त्रिगंशः नाकः षट्त्रिगंश इति षट् त्रिगंशः विवर्त इति विवर्तः अष्टाचत्वारिगंश इत्यष्टाचत्वारिगंशः धर्त्रः चतुष्टोम इति चतुः स्तोमः एकया अस्तुवता प्रजा इति प्रजाः अधीयन्त प्रजापतिरिति प्रजापतिः अधिपतिरित्यधिपतिः आसीत् तिसृभिरिति तिसृभिः अस्तुवता ब्रह्मा असृज्यत ब्रह्मणः पतिः अधिपतिरित्यधिपतिः आसीत् पञ्चभिरिति पञ्चाभिः अस्तुवता भूतानि असृज्यन्त भूतानां पतिः अधिपतिरित्यधिपतिः आसीत् सप्तभिरिति सप्ताभिः अस्तुवता सप्तऋषय इति सप्त ऋषयः असृज्यन्त धाता अधिपतिरित्यधिपतिः आसीत् नवभिरिति नवभिः अस्तुवता पितरः असृज्यन्त अदितिः अधिपत्नीत्यधिपत्नी आसीत् एकादशभिरित्येकादशभिः अस्तुवता ऋतवः असृज्यन्त आर्तवः अधिपतिरित्यधिपतिः आसीत् त्रयोदशभिरिति त्रयोदशभिः अस्तुवता मासाः असृज्यन्त संवत्सर इति संवत्सरः अधिपतिरित्यधिपतिः ओम संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं
चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वनातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిదే తేనెమో విరసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిదే తేనెమో విరసము చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము కలయురతి కాంక్షలను కరుణారసము కలయు రతి కాంక్షలను కరుణారసము అలరుమై పులకలను అద్భుత రసం అవధరించగదయ్య అన్ని రసములు నీవు తివురుచునవ్వెనిదే తేనెమో విరసము తరుణి సరసములను తగు హాస్యరసము పరుషంపు విరహాన భయరసంబు తరుణి సరసములను తగు హాస్యరసము పరుషంపు విరహాన భయరసంబు బెరయు నిబ్బరములను బీభత్సరసము గరిమమరు యుద్ధాన ఘన రౌద్ర రసము అవధరించగదయ్య అన్ని రసములు నీవు తివురుచునవ్వెనిదే తేనెమో విరసము
आसीत् पञ्चदशभिरिति पञ्चदशाभिः अस्तु बत क्षत्रम् असृज्यत इन्द्रः अधिपतिरित्यधिपतिः आसीत् सप्तदशभिरिति सप्तदशाभिः अस्तु बत पशवः असृज्यन्त बृहस्पतिः अधिपतिरित्यधिपतिः आसीत् नवदशभिरिति नवदशाभिः अस्तु बत शूद्रार्याविति शूद्र अर्यौ असृज्येताम् अहोरात्रे इत्यहः रात्रे अधिपत्नी इत्यधिपत्नी आस्ताम् एकविंशत्येत्येकविंशत्या अस्तु बत एकशफ इत्येकशफाः पशवः असृज्यन्त वरुणः अधिपतिरित्यधिपतिः आसीत् त्रयोविंशत्येति त्रयः विंशत्या अस्तु बत क्षुद्राः पशवः असृज्यन्त पूषा अधिपतिरित्यधिपतिः आसीत् पञ्चविंशत्येति पञ्चविंशत्या अस्तु बत आरण्याः पशवः असृज्यन्त वायुः अधिपतिरित्यधिपतिः आसीत् सप्तविंशत्येति सप्तविंशत्या अस्तु बत द्यावा पृथिवी इति द्यावा पृथिवी वीति ऐताम् वसवः रुद्राः आदित्याः अणुवीति आयन् तेषाम् आधिपत्यमित्याधिपत्यम् आसीत् नवविंशत्येति नवविंशत्या अस्तु बत वनस्पतयः असृज्यन्त सोमः अधिपतिरित्यधिपतिः आसीत् एकत्रिंशतेत्येकत्रिंशता अस्तु बत प्रजा इति प्राजाः असृज्यन्त यावानां च अयावानां च आधिपत्यमित्याधिपत्यम् आसीत् त्रयस्त्रिंशतेति त्रयः त्रिंशता अस्तु बत भूतानि अशाम्यन् प्रजापतिरिति प्रजापतिः परमेष्ठी अधिपतिरित्यधिपतिः आसीत् इयम् एव सा या प्रथमाव्यौच्छदिति वि औच्छत् अन्तः अस्याम् चरति प्रविष्टेति प्रविष्टा वधूः जजान नवगदिति नवागत जनित्री त्रयः एनाम् महिमानः सचन्ते छन्दस्वती इति उषसा पेपिशाने इति समानम् योनिम् अन्विति सञ्चरन्ति इति संचरन्ति सूर्यपत्नी इति सूर्यपत्नी वीति चरतः प्रजानती इति प्रजानती केतुम् कृण्वाने इति अजरे इति भूरि रेतसेति भूरि रेतसा यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा